राष्ट्रीय खेल दिवसावसरे हॉकी क्रीडनायकस्य मेजर ध्यानचन्दस्य जयन्तिः आमान्यते। राष्ट्रपति रामनाथ कोविन्दो अद्य दृश्य श्रव्य परान्तर्जालीय माध्यमेन राष्ट्रीय खेल पुरस्कारान् प्रदास्यते। प्रधानमंत्री नरेंद्र मोदी अद्य अपराह्ने 12:30 रानी लक्ष्मीबाई केन्द्रीय कृषि विश्वविद्यालयस्य प्राशासनिक भवनं दृश्य श्रव्य परान्तर्जालीय माध्यमेन लोकार्पयिष्यते। कृषि शिक्षा शोध चेति क्षेत्रेषु गतिवर्धनाय वर्तते अयं विकासक्रमः। जम्मूकश्मीरे सुरक्षाबलेन आतंकवादिभिः साकं प्रतिसंघर्षे 2 आतंकिनो व्यापादितौ। एको वीरभटो अपि व्रणितः। क्षेत्रे अन्वेषणाभियानं प्रचलति। ह्यः शोपियायाम् अपि 4 आतंकिनो व्यापादिता आसन्। अधिभारतं महाविद्यालयेषु विश्वविद्यालयेषु च अन्तिमवर्षीय परीक्षाः समायोजयितुं विश्वविद्यालय अनुदान आयोगस्य निर्णयः उदरीकृतः सर्वोच्च न्यायालयेन। प्रोक्तं राज्यानि विश्वविद्यालयानि च सितंबर मासान्तं यावत् परीक्षा आयोजनाय निर्दिष्टम्। देशस्य नैकेषु राज्येषु तोयप्लवस्थितिः गभीरायते। बिहारे तोयप्लवस्थितौ परिष्कारो दृश्यते। ओडिशायां 5 जनाः कालकवलिताः। साहाय्योद्धारकार्ये सजवं सन्ति तत्पराणि। अपि च कोरोना इति वैश्विक संक्रमणं विरुध्य भारतीय संघर्षः प्रवर्धतेतराम्। गत 24 होरायां 60,000तोऽप्यधिकाः जनाः रोगान् मुक्ताः। स्वास्थ्यलाभे परिष्कारः प्रतिशतं 2.8% परिमितो जातः। अभिवादये, अहमस्मि ऋचा। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तरेण। प्रत्येक वर्षम् इव अस्मिन् वर्षे अपि अगस्त मासस्य 29 दिवसे राष्ट्रीय खेल दिवसावसरे क्रीडा जगति भारताय विशिष्ट योगदानं कुर्वाणः क्रीडकाः राष्ट्रीय खेल पुरस्कारैः सम्मानयिष्यन्ते। अयं प्रथमो अवसरो विद्यते यदा 5 क्रीडकाः खेलरत्ना अलङ्करणेन अलङ्क्रियन्ते। ऐषमः खेलरत्न पुरस्कारः प्राप्तेषु अन्यतमः सन्ति रोहित शर्मा, मनिका बत्रा, मरियप्पन थानगावेलु, विनेश फोगाट, रानी रामपालश्च इति। इतः प्राक् अस्य शताब्दस्य 16 वर्षे ओलम्पिक क्रीडावर्षे 4 क्रीडकाः खेलजगतः सर्वोच्चसम्मानेन समामानिताः आसन्। एतत् क्रमे 29 क्रीडकेभ्यो अर्जुन पुरस्कारः प्रदास्यते। प्रथमवारम् 8 दिव्यांग क्रीडा पुरस्कारः अपि प्रदास्यन्ते। अवधेयास्पदं वर्तते यत् कोरोना इति वैश्विक संक्रमण निध्याय ऐषमः खेल पुरस्कारः दृश्य श्रव्य परान्तर्जाल माध्यमेन प्रदास्यन्ते। प्रधानमंत्री नरेंद्र मोदी अद्य अपराह्ने 12:30 उत्तर प्रदेशीयं रानी लक्ष्मीबाई केन्द्रीय कृषि विश्वविद्यालयस्य प्राशासनिक भवनं दृश्य श्रव्य परान्तर्जालीय माध्यमेन लोकार्पयिष्यते। केन्द्रीय कृषि मंत्री नरेंद्र सिंह तोमरो न्यगदत् यत् कृषि शिक्षा शोध चेति क्षेत्रेषु गतिवर्धनाय केन्द्र प्रशासनम् अनवरतं कार्याणि आचरति। अस्मिन्नेव क्रमे अयं विकासक्रमः उपकल्पितः। कोरोना इति वैश्विक संक्रमण काले परीक्षाः आयोजयितुं विश्वविद्यालयस्य अन्तिमवर्षीय छात्र संबद्ध प्रकरणे उच्चतम न्यायालयेन स्वीय निर्णयः संश्रावितः। उच्चतम न्यायालयेन स्पष्टीकृतं यत् अन्तिमवर्षीय छात्रेभ्यः परीक्षाः समायोज्यन्ते। न्यायालयेन प्रोक्तं यदि किञ्चित् राज्यं परीक्षायोजने काठिन्यम् अनुभवति तत् विश्वविद्यालयानुयोगं प्रति संपर्क साधयितुं शक्नोति। न्यायालयेन स्पष्टीकृतं यत् राज्यानि परीक्षायोजनं विनैव छात्रा नैव प्रोन्नति क्रियन्ते। सबसे पहले तो मैं उच्चतम न्यायालय के निर्णय का मैं स्वागत करता हूं। माननीय उच्चतम न्यायालय ने ये भी कहा है कि यदि कोई राज्य 30 सितंबर की जो डेट है उसको लेकर के बिकॉज ऑफ द कोविड-19 पेंडेमिक कुछ वहाँ दिक्कतें हैं परीक्षा संचालित करने में, तो यूजीसी को लिख सकता है, यूजीसी को रिप्रेजेंटेशन दे सकता है और उसमें पुनः विद्यार्थियों के स्वास्थ्य, उनकी सुरक्षा, उनके बेहतर भविष्य, इसको ध्यान में रखते हुए उचित निर्णय लिया जाएगा।
देशस्य नैकेषु राज्येषु तोयप्लवस्थितिः गभीरायते। बिहारे तोयप्लवस्थितौ परिष्कारो दृश्यते। यद्यपि राज्यस्य 16 जनपदाः तोयप्लवविभीषिकां सम्मुखीकुर्वन्ति, परिष्कारस्थित्यां सत्यां जनाः स्वीयगृहं प्रति गच्छन्तः सन्ति। राष्ट्रियापत्प्रतीकारबलस्य राज्यापत्प्रतीकारबलस्य च 21 दलानि साहाय्योद्धारकार्ये सजवं सन्ति तत्पराणि। ग्रामपञ्चायतेभ्यो स्वच्छभारताभियानान्तर्गतं धनं सुलभायितम्। ऋतुविज्ञान विभागेन आगामी 24 होरासु अतिवृष्टिः संचेतना प्रख्यापिता। उत्तर प्रदेशे शुक्रवासरे तोयप्लवस्थितौ सामान्य परिष्कारो दरीदृष्टः, किन्तु राज्यस्य 18 जनपदाः सन्ति दुष्प्रभाविताः। पश्चिमे उत्तर प्रदेशे गत 24 होरावधौ कतिपयस्थलेषु धारासारवृष्टिः अवलोकिता। ऋतुविज्ञान विभागेन आगामी 24 होरासु अतिवृष्टिः संभाविता। ओडिशायाः कतिपय क्षेत्रेषु अतिवृष्टि कारणेन सामान्य जनजीवनं दुष्प्रभावितम् अजायत। राज्ये आपत्स्थितिः सम्मुखीकर्तुं राज्यापत्प्रतीकारबलं च वर्तते सन्नद्धे। ऋतुविज्ञान विभागेन मध्यप्रदेशे अनारतं जाजायमानेन वृष्टिकारणेन राज्यस्य 6 जनपदेषु विशेषावधानता पुरस्सरं सचेतनाः सन्ति प्रख्यापिताः। असमे जलौघकारणेन समुपजातहानिं समाकलयितुं केन्द्रप्रशासनीयं 6 सदस्यात्मकं दलं दिल्लीं प्रत्यावर्तितम्। दलेन राज्यस्य स्वीय 3 दिवसीय यात्रायां 7 जलौघ दुष्प्रभावित राज्याणां यात्रा सम्पादिता। एतेषु जनपदेषु आधारभूत संरचनां समेत्य पशुधनमपि दुष्प्रभावितं वर्तते। एतत् दलं गृहमन्त्रालयं साहाय्यराशिविषये एकं विस्तृतं विवरणं प्रस्तोष्यते। अपरतः असम प्रशासनेन केन्द्रप्रशासनात् अन्तरिम प्रतिवेदने 23 कोटि रूप्यकात्मिकः क्षतिपूर्तराशिः अभियाचितः अस्ति। कोरोना इति वैश्विक संक्रमणं विरुध्य भारतीयः संघर्षः प्रवर्धतेतराम्। गत 24 होरायां 60,000तोप्यधिकाः जनाः रोगान् मुक्ताः। स्वास्थ्यलाभे परिष्कारः प्रतिशतं 2.8% परिमितो जातः। आहत्य 26 प्रायः जनाः रोगान् मुक्ताः। देशे अनवरतं परीक्षणानि विधीयन्ते। मोदी प्रशासनस्य प्रभावशाली योजनासु अन्यतमायाः प्रधानमंत्री जनधन योजनायाः 6 वर्षाणि पूर्णतां गतानि। अस्य शताब्दस्य 14 वर्षे शासनाधिरूढे सति प्रधानमंत्री नरेंद्र मोदी अगस्त मासस्य 15 दिने प्रारब्धा आसीत्। अस्याः उद्देश्यं जनेभ्यो वित्तकोश सौविध्यप्रदानम् आसीत्। अस्याः योजनायाः 6 वर्षाणि व्यपगते सति प्रधानमन्त्रिणा मोदिना ट्वीट इति अन्तर्जाल संवाद तंत्र माध्यमेन जनेभ्यः स्वीयाः शुभकामनाः वितरिताः। अपि च इत्येतत् सम्बद्ध तथ्यानि जनसमक्षीकृतानि। तेन ट्वीटालेखे व्यलेखि यत् प्रधानमन्त्री जनधन योजना कारणेन नैकेषां परिवाराणां भावि जीवनं सुरक्षीभवत्। लाभार्थिषु बृहत्तम संख्याः ग्रामीणक्षेत्रीयाः महिलाश्च वर्तन्ते। अहं तेषां समेषाम् अभिनन्दनं करोमि ये प्रधानमन्त्री जनधन योजनायां सफलीकर्तुं प्रयासान् विहितवन्तः। वित्त राज्य मंत्री अनुराग ठाकुरो अवसरे अस्मिन् प्रावोचत् यत् प्रधानमन्त्रिणो मोदिनो नेतृत्व क्षमता कारणेन एतत् सर्वं सफलीभूतम्। तेन देशवासिभ्यो धन्यवादो विज्ञापितः। Under the leadership of Prime Minister Narendra Modi ji, Pradhan Mantri Jan Dhan Yojana has brought the unbanked into the banking system, expanded the financial architecture of India, and brought financial inclusion to over 40 crore account holders. I must emphasize that a majority of the beneficiaries are women and most of the accounts are from rural India. I take this opportunity to thank Prime Minister Modi for his vision and all the bank officials, bank mitras and the citizens at large for making this a success and powerful tool towards the vision of Atmanirbhar Bharat. विदेश व्यवहार मंत्रिणा डॉक्टर सुब्रमण्यम जयशंकरेण आतंकवादः कठोरतया विनिन्दितः। 29 दरबारी सेठ स्मृतौ समायोजिते कार्यक्रमे संबोधयन् असौ आतंकवादं समाजाय कर्करोगत्वेन प्रत्यपादयत्। तेन प्रोक्तं यानि राष्ट्राणि आतंकवादं प्रशिक्षितवन्तः ते अधुना आतंकवाद पीडिता इव मिथ्या प्रदर्शनं कुर्वन्ति। विदेश व्यवहार मंत्रिणा आतंकवादस्य आधारभूत समर्थन तंत्रं पिधातुं वैश्विक तंत्रस्य आवश्यकता सबलं प्रतिपादिता।
States that have turned the production of terrorists into a primary export have attempted, by the dint of bland denials, to paint themselves also as victims of terror. But as we have seen last week, sustained pressure through international mechanisms to prevent the movement of funds for terror groups and the front agencies can work. It has eventually compelled a state complicit in aiding, abetting, training, and directing terror groups and associated criminal syndicates to grudgingly acknowledge the presence of wanted terrorists and organized crime leaders on its territory. The struggle against terror and those who aid and abet it is work in progress. It remains for the international system to create the necessary mechanisms to shut down the structures that support and enable terrorism, whether in South Asia or across the globe. कोरोना इति वैश्विक संक्रमणस्य विवर्धिते काले संसदः प्रावृत सत्राय सज्जाः जवीया गत्या विधीयन्ते। एतदर्थं सुदृढ प्रबन्धाः परिवर्तनानि च विधाय सत्रम् इदं प्रारप्स्यते इत्याकल्प्यते। अस्मिन्नेव क्रमे लोकसभाध्यक्षः ओम बिडलाः सत्र सम्बन्धित सज्जताः सम्पूरयितुं स्वास्थ्य मन्त्रालयस्य अखिल भारतीय आयुर्विज्ञान संस्थानस्य भारतीय चिकित्सानुसन्धान परिषदः रक्षानुसन्धान संघटनस्य दिल्ली प्रशासनस्य स्वास्थ्य विभागस्य च विशेषज्ञैः साकम् उपवेशनं समाचरत्। हमारी कोशिश है कि व्यापक स्वास्थ्य सुरक्षा के इंतजाम के साथ सदन को सुरक्षित तरीके से चलाया जाए। लोकसभा का सत्र एक महत्वपूर्ण सत्र है और जिस संकट के समय चल रहा है, हमें आशा है कि सत्र सुचारू रूप से चलेगा, व्यवस्थित चलेगा। सभी माननीय संसद सदस्य व्यापक रूप से कोविड संक्रमण की गाइडलाइन का पालन करते हुए सत्र चलाने में सहयोग करेंगे। जापानदेशीयः प्रधानमन्त्री शिंजो आबे स्वास्थ्य समस्या कारणेन शुक्रवासरे स्वीय पदात् संन्यस्तः। 65 वर्षीयो आबे दीर्घकालात् उदरसम्बद्धरोगं सम्मुखीकुरुते। असौ अस्मिन् मासे 17-24 च दिवसे चिकित्सालयम् अपि प्रवेशितः आसीत्। धन्यास्पदं तथ्यमिदं यत् अगस्त मासे एव शिंजो आबे वर्यः प्रधानमन्त्रीरूपेण सार्ध 6 वर्षाणि समपूरयत् आसीत्। तदीय अस्वास्थ्य विषये प्रधानमन्त्री मोदी दुःखं प्राकाटयत्। प्रधानमन्त्री अवोचत् यत् मम प्रियमित्र शिंजो आबे भवदीय अस्वास्थ्य विषये ज्ञात्वा दुःखायते। अचिरमेव भवत्कुशल नेतृत्वद्वारा व्यक्तिगत प्रतिबद्धता कारणेन च भारत जापान सहभागिता नूतन शिखरसानौ सम्प्राप्ता एवञ्च अतोऽपि सुदृढा अजायत। अहं भवत्कुशलायै शीघ्र स्वास्थ्य लाभायै कामये प्रार्थयामि च। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।